मुखम किमस्यासीत् किं बाहु किमुरुपाद उच्यते ब्राह्मणों से मुखमासीत् बाहुराजन्यः कृता उरुतद्वैषा पदव्यांगुशूद्रो अजायत चंद्रमा मनसो जात चक्षोः सूर्यो अजायत श्रोत्राद् वायुष्य प्राणश मुखादग्निर्जात ओम नाभ्या आसीत् अंतरिक्षगो शीर्षणोर्देवो समवर्त पदव्यां भूमिर्जः श्रोत्रा तथा लोकामकल्पयन् ओम जत्पूरुषेण विका देवा यज्ञपदन्मत वसन्तोस्य सीदाज्यं ग्रीकमेन्मशरद्भिः ओम सप्ताहसन परिधय श्री सप्तसमिदाकृतः देवा जन्दनमानाबद्धन पुरुषं पशुम यज्ञेन यज्ञमयजन्त देवासा निधर्माणि व्रतमान्यसन्न तेहनाक महिमानः सजन्त चत्र पूर्वे साध्याः सन्ति देवाः ओम अद्व्याः संवृतः पृथग्वै रसाच विश्वकर्मणः समवर्तदाग्रे तत्सत्पष्टा विदधतु ममितमंसते माजनमग्रेः वेदाहमेदं पुरुषं महन्तमादित्यवर्णं नमसा पुरस्तात् तमेव विदित्वा तिमृत्तिमेति नान्यः पन्था विदधेयनाय प्रजापतिश्चरति गर्भे अन्तर्जाह्यमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन्